Adishankaras Upadesha Sahasri, Chapter 18, Shloka 121 to end of Shloka. As the Shloka is too long for a single video, I have divided the entire Shlokas into 4 parts. This is the fourth and the last part. Shloka 121. Samyak samshayamityoktaha pratyaya vyabhichariणः ekaivaavagatisteshu भेदस्तु pratyayarpitः. Shloka 122. Adhibhedad yatha bhedo maneravagatestatha ashuddhihi parinamascha sarvam pratyaya samshrayat. Shloka 123. Prathanam grahanam siddhihi pratyyanamihanyatah aparokshyat tadevoktam anumanam pradeepavat. Shloka 124. Kimagnyam grahyet kaschid pramanena tu kenachit vinaiva tu pramanena nivrityanyasya sheshatah. Shloka 125. Shabdhenaiva pramanena nivrittischedihochyate adhyakshasya prasiddhavat shunyataiva prasajyate. Shloka 126. Chetanastvam katham deha iti chenna prasiddhitah chetanasyaanyata siddhavevam syadanyaha natah. Shloka 127. Adhyakshaha swayamastyeva chetanasya parokshatah tulyayevam prabodhasyad ajñasya sattvavadinam. Shloka 128. Ahamajñasisham chedam iti lokasmrteriha karanam karma karta cha siddhastvekakshane kila. Shloka 129. Pramanyepi smritehe shegryad yogapadhyam vibhavyate kramena grahanam purvam smritehe paschad tathaiva cha. Shloka 130. Ajñasisham idam mam cheti apeksha jayate dhruvam visheshopekshate yatra tatra naivaika kalata. Shloka 131. Atmano grahane chapi trayanamiha sambhavat atmanyasakta kartrutvam na syad karanakarmanah. Shloka 132. Vyaptumishtam cha yat karatuhu kriyaya karma tat smrutam atohi kartrutantratvam tasyeshtam nanyatantrata. Shloka 133. Shabdhad vanumitervapi pramanadva tathonyatah siddhihi sarva padarthanam syadajñam pratinanyatha. Shloka 134. Adhyakshasyapi siddhi syat pramanena vinaiva vam vinasvasya prasiddhistu nagyam pratyupayujyate. Shloka 135. Tasvaivajñatvamishtam ched jñatatvenyamitir अन्यस्यैवाज्ञतायां च तद्विज्ञाने ध्रुवा भवेत्. Shloka 136. ज्ञातता स्वामलाभो वा सिद्धिः स्यादन्यदेव वा ज्ञातत्वेनन्तरक्तौ त्वं पक्षौ संस्मर्तुमर्हसि. Shloka 137. सिद्धिः स्यात् स्वात्मलाभश्चेद् यत्नस्तत्र निरर्थकः
सर्वलोकप्रसिद्धत्वात् स्वहेतुभ्यस्तु वस्तुनः। श्लोका 138। ज्ञानज्ञेयादिवादेतः सिद्धिर्ज्ञातत्वमुच्यते। अध्यक्षाध्यक्षयोः सिद्धिं ज्ञेयत्वं नात्मलाभताम्। श्लोका 139। स्पष्टत्वं कर्मकर्तादेः सिद्धता यदि कल्प्यते। स्पष्टता स्पष्टते स्याताम् अन्यस्यैव न चात्मनः। श्लोका 140। अद्रष्टुर्नैव चान्धस्य स्पष्टीभावो घटस्य तु। कर्त्रादेहे स्पष्टतेष्टा चेद् द्रष्टृताध्यक्षकर्तृका। श्लोका 141। अनुभूतेः किमन्यस्मिन् स्यात् तवापेक्षया वद। अनुभवितरीष्टा स्यात् सोऽप्यनुभूतिरेव नः। श्लोका 142। वाक् अभिन्नोऽपि हि बुद्ध्यात्मा विपर्यासितदर्शनैः ग्राह्यग्राहकसंवित्ति भेदवानिव लक्ष्यते सिक्। श्लोका 143। भूतिर्येषां क्रिया सैव कारकं सैव चोच्यते। सत्वं नाशित्वमस्याश्चेत् सकर्तृत्वं तथेष्यताम्। न कश्चित् चेष्यते धर्म इति चेत् पक्षः नताम्। श्लोका 144। नन्वस्तित्वादयो धर्मा नास्तित्वादिनिवृत्तयः। न भूतेस्तर्हि नाशित्वं स्वालक्षण्यं हि ते। श्लोका 145। स्वलक्षणावधिर्नाशो नाशो नाशनिवृत्तिता। अघोरसत्वं गोत्वं ते न तु तद्गोः स्वलक्षणम्। श्लोका 146। क्षणवाच्योऽपि योऽर्थः स्यात् सोऽप्यन्याभाव एव ते। भेदाभावेऽप्यभावस्य भेदो नामभिरिष्यते। श्लोका 147। नामभेदैरनेकत्वम् एकस्य स्यात् कथं तव। अपोहो यदि भिन्नानां वृत्तिस्तस्य कथं गवी। श्लोका 148। नाभावा भेदकाः सर्वे विशेषा वा कदाचन। नाम जात्यादयो यद्वत् संविदस्ते विशेषतः। श्लोका 149। प्रत्यक्षम् अनुमानं वा व्यवहारे यदिच्छसि द्रियादारकभेदैः तदभ्युपेयं ध्रुवं भवेत्। श्लोका 150। तस्मान् नीलं तथा पीतं घटादिर्वा विशेषणं संविदस्तदुपेत्यं स्याद् येन चाप्यनुभूयते। श्लोका 151। रूपादीनां यथान्यः स्याद् ग्राह्यत्वाद् ग्राहकस्तथा। प्रत्ययस्य तथान्यः स्याद् व्यञ्जकत्वात् च दीपवत्। श्लोका 152। अध्यक्षस्य दृशेः कीदृक् सम्बन्धः सम्भविष्यति। अध्यक्रियेण तु दृश्येन मुक्त्वान्यो द्रष्टृदृश्यताम्। श्लोका 153। अध्यक्षेण कृत्वा दृष्टिर्दृश्यं व्याप्नोत्यतापि वा। नित्याध्यक्षकृतः दक्षिद् उपकारो भवेत् धियाम्। श्लोका 154। न चोक्तस्थन्निभत्वं प्राक् संव्याप्तिश्च घटादिषु। यथा लोकादिसंव्याप्तिः व्यञ्जकत्वाद्ध्यस्तथा। श्लोका 155। आलोकस्थो घटो यद्वद् बुद्ध्यारूढो भवेत् तथा। धीव्याप्तिः स्याद् घटारोः धियो व्याप्तौ कर्मो भवेत्।
श्लोका 156 पूर्वं स्यात् प्रत्ययव्याप्तिः ततोऽनुग्रह आत्मनः कृत्स्नाध्यक्षस्य सोयुक्तः कालाकाशादिवत् क्रमः श्लोका 157 विषयग्रहणं यस्य कारणापेक्षया भवेत् सत्येव ग्राह्यशेषे च परिणामी स चित्तवत् श्लोका 158 अध्यक्षो अहम् इति ज्ञानं बुद्धेरेव विनिश्चयः नाध्यक्षस्य विशेषत्वान् न तस्यास्ति परो यतः श्लोका 159 कर्त्रा चेदहमित्येवम् अनुभूयेत मुक्तता सुखदुःखविनिर्मोको नाहङ्कर्तरि युज्यते श्लोका 160 देहादावभिमानोत्थो दुःखीति प्रत्ययो ध्रुवम् कुण्डलिप्रत्ययो यद्वत् प्रत्यगात्मभिमानिनाम् श्लोका 161 बाध्यते प्रत्ययेनेह विवेकेन विवेकवान् विपर्यये सदन्तं स्यात् प्रमाणस्य प्रमाणतः श्लोका 162 दाहच्छेदविनाशेषु दुःखित्वं नान्यथात्मनः नैव ह्यन्यसदाहाद् आवन्यो दुःखी भवेत् क्वचित् श्लोका 163 अस्पर्शत्वाद् अदेहत्वान् नाहं दाह्यो यतः सदा तस्मान् मिथ्याभिमानोत्थं मृते पुत्रे मृतिर्यथा श्लोका 164 कुण्डल्यहमिति ह्येतद् बाध्येतैव विवेकिनां दुःखीति प्रत्ययस्तद्वत् केवलाहं धिया सदा श्लोका 165 सिद्धे दुःखित्व इष्टं स्याद् तच्चकित्वं सदात्मनः मिथ्याभिमानतो दुःखी तेनार्थापादनक्षयः श्लोका 166 अस्पर्शोऽपि यथा स्पर्शम् अचलश्चलनादि च अविवेकात् तथा दुःखं मानसं चात्मनीक्षते श्लोका 167 विवेकात्मधिया दुःखं नुध्यते चल्चादिवत् अविवेकस्वभावेन नमो गच्छत्यनिच्चतः श्लोका 168 तदानुदृश्यते दुःखं नैश्चल्ये नैव तस्य तत् प्रत्यगात्मनि तस्मात् तद्दुःखं नैवोपपद्यते श्लोका 169 त्वं सतोर्तुल्यनीडतान् नीलाश्ववदिदं भवेत् निर्दुःखवाचिना योगात् त्वं शब्दस्य तदर्थथा श्लोका 170 प्रत्यगात्माभिहानेन तच्छब्दस्य युतेस्तथा दशमस्त्वम् असीत्येवं वाक्यं स्यात् प्रत्यफात्मनि श्लोका 171 स्वार्थस्य ह्यप्रहाणेन विशिष्टार्थसमर्पकौ प्रत्यगात्मावगत्यन्तौ नान्योर्थोऽर्थात् विरोध्यतः श्लोका 172 नवबुद्ध्यपहाराद्धि स्वात्मानं दशपूरणम् असस्यं ज्ञातुमेवेच्छेत् स्वमात्मानं जनस्तथा श्लोका 173 अविद्याबद्धचक्षुष्ट्वात् कामापहृतधीः सदा विविक्तं दृशिमात्मानं नेक्षते दशमं यथा श्लोका 174 दशमस्त्वमसीत्येवं तत्त्वमस्यादिवाक्यतः स्वमात्मानं विजानाति कृत्स्नान्तः करणे क्षणम् श्लोका 175 इदं पूर्वमिदं पश्चात् पदं वाद्ये भवेदिति नियमो नैव वेदेऽस्ति
पदसङ्गत्यमर्थतः। श्लोका 176 वाक्ये हि श्रूयमाणानां पदानामर्थसंस्मृतिः अन्वयव्यतिरेकाभ्यां ततो वाक्यार्थबोधनम्। श्लोका 177 यदा नित्येषु वाक्येषु पदार्थस्तु विविच्यते वाक्यार्थज्ञानसङ्क्रान्त्यै तदा प्रश्नो न युज्यते। श्लोका 178 अन्वयव्यतिरेकोक्तिः पदार्थस्मरणाय तु स्मृत्यभावे न वाक्यार्थो ज्ञातुं शक्यो हि केनचित्। श्लोका 179 तत्त्वमस्यादिवाक्येषु त्वं पदार्था विवेकतः व्यज्यते नैव वाक्यार्थो नित्यमुक्तोऽहमित्यतः। श्लोका 180 अन्वयव्यतिरेकोक्तिः तद्विवेकाय नान्यथा त्वं पदार्थविवेके हि पाणावर्पितविल्ववत्। श्लोका 181 वाक्यार्थो व्यज्यते चैवं केवलोऽहं पदार्थतः दुःखीत्येतदपोहेन प्रत्यगात्मविनिश्चयात्। श्लोका 182 तत्रैवं सम्भवत्यर्थे श्रुतः नाश्रुतार्थदिः नैवं कल्पयितुं युक्ता पदवाक्यार्थकोविदैः। श्लोका 183 प्रत्यक्षादीनि भादेरन् कृष्णलादिषु पाकवत् अक्षयादिनिभैरेतैः कथं स्याद् वाक्यबाधनम्। श्लोका 184 दुःख्यस्मीति सति ज्ञाने निर्दुःखीति न जायते प्रत्यक्षादिनिभत्वेऽपि वाक्यान् न व्यभिचारतः। श्लोका 185 स्वप्ने दुःख्यहमध्यासं दाहच्छेदादिहेतुतः तत्कालभाविभिः वाक्यैः न बाधः क्रियते यदि। श्लोका 186 समाप्तेस्तर्हि दुःखस्य प्राक्च तद्बाधयिष्यताम् न हि दुःखस्य सन्तानो भ्रान्तेर्वा दृश्यते क्वचित्। श्लोका 187 प्रत्यगात्मन आत्मत्वं दुःख्यस्मीत्यस्य बाधया दशमं नवमस्येव वेदचेदविरुद्धता। श्लोका 188 नित्यमुक्तत्वविज्ञानं वाक्याद्भवति नान्यतः वाक्यार्थस्यापि विज्ञानं पदार्थस्मृतिपूर्वकम्। श्लोका 189 अन्वयव्यतिरेकाभ्यां पदार्थः स्मर्यते ध्रुवम् एवं निर्दुःखमात्मानम् अक्रियं प्रतिपद्यते। श्लोका 190 सदैवेत्यादिवाक्येभ्यः प्रमास्फुटतरा भवेत् दशमस्त्वम् असीत्यस्माद् यथैवं प्रत्यगात्मनि। श्लोका 191 प्रबोधेन यथा स्वप्नं सर्वं दुःखं निवर्तते प्रत्यगात्मधिया तद्वद् दुःखित्वं सर्वदात्मनः। श्लोका 192 कृष्णलादौ प्रमाजन्म तदन्यार्था मृदुत्वतः तत्त्वम् अस्यादिवाक्येषु न त्वेवमविरोधतः। श्लोका 193 वाक्ये तत् त्वमसीत्यस्मिन् ज्ञातार्थं तदसि द्वयम् त्वमर्थस्मृत्य साहाय्याद् वाक्यं नोत्पादयेत् प्रमाम्। श्लोका 194
तत्त्वमोस्तुल्यनीडार्थम् असीत्येतत्पदं भवेत्। तच्चब्दः प्रत्यगात्मार्थः तच्चब्दार्थः त्वमस्तथा। श्लोक 195। दुःखित्वा प्रत्यगात्मत्वं वारयेतामुभावपि एवं च नेति नेत्यर्थं गमयेतां परस्परम्। श्लोक 196। एवं तत्त्वमसीत्यस्य गम्यमाने फले कथम् अप्रमाणत्वमस्योदत्वा क्रियापेक्षत्वमुच्यते। श्लोक 197। तस्माद् आद्यन्तमध्येषु कुर्वित्येतद्विरोध्यतः न कल्प्यमश्रुतत्वाच्च श्रुतत्यागोऽप्यनर्थकः। श्लोक 198। यथानुभूयते तृप्तिः भुजेर्वाक्यान् न गम्यते वाध्यस्य विधृतिस्तद्वद् घोषकृत्पायसि क्रियः। श्लोक 199। सत्यमेव मनात्मार्थे वाक्यात् परोक्षबोधनम् प्रत्यगात्मनि न त्वेवं संह्याप्राप्तिवदध्रुवम्। श्लोक 200। स्वसंवेद्यत्वपर्यायः स्वप्रमाणक इष्यताम् निवृत्तावह्मः सिद्धः स्वात्मनोऽनुभवश्चनः। श्लोक 201। बुद्धीनां विषयो दुःखं ता यस्य विषया मताः कुतोऽस्य दुःखसम्बन्धो दृशेः स्यात् प्रत्यगात्मनः। श्लोक 202। दृशिरेवानुभूयेत स्वेनैवानुभवात्मना तदा भासतया जन्म धियो स्यान्भवः स्मृतः। श्लोक 203। अशनायादिनिर्मुक्तः सिद्धो मोक्षस्त्वमेव सः श्रोतव्यादितवेत्येतद् विरुद्धं कथमुच्यते। श्लोक 204। सेत्स्यतीत्येव चेत्तत् स्याच्छ्रवणादि तदा भवेत् मोक्षस्यानित्यतैवं स्याद् विरोध्येवान्यथा वचः। श्लोक 205। श्रोतृश्रोतव्ययोर्भेदो यदिष्टः स्याद् भवेदिदम् इष्टार्थकोप एवं स्यान् न युक्तं सर्वथा वचः। श्लोक 206। सिद्धो मोक्षोऽहम् इत्येवं ज्ञात्वात्मानं भवेद् यदि चिकीर्षुर्यः स मूढात्मा शास्त्रं चोद्घाटयत्यपि। श्लोक 207। न हि सिद्धस्य कर्तव्यं सकार्यस्य न सिद्धता उभयालम्बनं कुर्वन् नात्मानं वञ्चयत्यसौ। श्लोक 208। सिद्धो मोक्षस्त्वम् इत्येतद् वस्तुमात्रं प्रदर्श्यते श्रोतुस्तथात्वविज्ञाने प्रवृत्तिः स्यात् कथं त्विति। श्लोक 209। कर्ता दुःख्यहमस्मीति प्रत्यक्षेनानुभूयते कर्ता दुःखी च मा भूवम् इति यत्नो भवेत् ततः। श्लोक 210। तद्विज्ञानाय युक्त्यादि कर्तव्यं श्रुतिरब्रवीत् कर्तृत्वाद्यनुवादेन सिद्धत्वानुभयाय तु। श्लोक 211। निर्दुःखो निष्क्रियो कामः सिद्धो मोक्षोऽहमित्यपि गृहीत्वैव विरुद्धार्थम् अदध्यात् कथमेव सः। श्लोक 212। स कामः सक्रियो सिद्ध इति मेऽनुभवः कथम् अतो मे विपरीतस्य
तद्भवान् वक्तुमर्हति। श्लोक 213 इहैव घटते प्रश्नो न मुक्तत्वानुभूतये प्रमाणेन विरोधीयः सोत्रार्थः प्रश्नमर्हति। श्लोक 214 अहं निर्मुक्त इत्येष सदसीत्यन्यमानजः प्रत्यक्षाभासजन्यत्वाद् दुःखित्वं प्रश्नमर्हति। श्लोक 215 पृष्ठमाकाङ्क्षितं वाच्यं दुःखाभावम् अभीप्सितं कथं हीदं निवर्तेत दुःखं सर्वात्मना मम। श्लोक 216 इति प्रश्नानुरूपं यद्वाच्यं दुःखनिवर्तकं श्रुतेः स्वात्मनि नाशङ्का प्रमाण्ये सति विद्यते। श्लोक 217 तस्मादात्मविमुक्तत्वं प्रत्याययति तद्वचः वक्तव्यं तु तथार्थं स्याद् विरोधे सति केनचित्। श्लोक 218 इतोऽन्योऽनुभवः कश्चिद् आत्मनो नोपपद्यते अविज्ञातं विजानतां विज्ञातारमिति श्रुतेः। श्लोक 219 त्वं पदार्थ विवेकाय सन्न्यासः सर्वकर्मणां साधनत्वं व्रजत्येव शान्तो दान्तादिशासनात्। श्लोक 220 त्वमर्थं प्रत्यगात्मानं पश्येदात्मानमात्मनि वाक्यार्थं तत आत्मानं सर्वं पश्यति केवलम्। श्लोक 221 सर्वमात्मेति वाक्यार्थे विज्ञातेस्य प्रमाणतः असत्वे ह्यन्यमानस्य विधिस्तं योजयेत् कथम्। श्लोक 222 तस्माद् वाध्यार्थविज्ञानान् नोर्ध्वं कर्मविधिर्भवेत् न हि ब्रह्मास्मि कर्तेति विरुद्धे भवतो धियौ। श्लोक 223 ब्रह्मास्मीति हि विध्येयं नैव कर्तेति बाध्यते सकामो बद्ध इत्येवं प्रमाणाभासजातया। श्लोक 224 शास्त्राद् ब्रह्मास्मि नान्योऽहम् इति बुद्धिर्भवेत् धृता यदा युक्ता तदैवं धीः यथा देहात्मधीरिति। श्लोक 225 सभयादभयं प्राप्तः तदर्थं यतते च यः स पुनः सभयं गन्तुं स्वतन्त्रश्चेत् न हीच्छति। श्लोक 226 यथेष्टाचरणप्राप्तिः सन्न्यासादिविधौ कुतः पदार्थाज्ञानबुद्धस्य वाध्यार्थानुभवार्थिनः। श्लोक 227 अतः सर्वमिदं सिद्धं यत्प्रागस्माभिरीर्तम्। श्लोक 228 यो हि यस्माद् विरक्तः स्यान् नासौ तस्मै प्रवर्तते लोकत्रयाद्विरक्त्वान् मुमुक्षुः किमितीहते। श्लोक 229 क्षुधया पीड्यमानोऽपि न विषं ह्यक्तुमिच्छति मिष्टान्नध्वस्तदृङ्जानन् नामूढस्तद् जिगत्सति। श्लोक 230 वेदान्तवाक्यपुष्पेभ्यो ज्ञानामृतमधुत्तमम् उज्जहारालिवद्यो नः तस्मै सद्गुरवे नमः। चैप्टर 19 श्लोक 1 प्रयुज्य तृष्णाज्वरनाशकारणं चिकित्सितं ज्ञानविरागभेषजम्।
न याति कामज्वरसन्निपातजाम् शरीरमाला शतयोगदुःखिताम्। श्लोका 2 अहं ममेति त्वम् अनर्थमीहसे परार्थमिच्छन्ति तवान्य ईहितम्। न तेऽर्थबोधो न हि मेऽस्ति चार्थिता ततश्च युक्तः शम एव ते मनः। श्लोका 3 यतो न चान्यः परमात् सनातनात् सदैव तृप्तोऽहमतो न मेऽर्थिता सदैव मुक्तश्च न कामये हितं यतस्व चेतः प्रशमाय तेऽधिकम्। श्लोका 4 षडूर्मिमालाभ्यतिवृत्त एव यः स एव चात्मा जगतश्च न श्रुतेः प्रमाणतश्चापि मया प्रपेद्यते मुधैव तस्माच्च मनस्तवेहितम्। श्लोका 5 तैः प्रशान्ते न हि सास्ति भेदधीर्यतो जगन्मोहमुपैति मायया ग्रहो हि माया प्रभवस्य कारणम् ग्रहाद् विमोके न हि सास्ति कस्यचित्। श्लोका 6 न मेऽस्ति मोहस्तव चैष्टितेन हि प्रबुद्धतत्त्वस्त्वसितो ह्यविक्रियः न पूर्वत्वत्तोत्तरभेदता हि नो वृथैव तस्माच्च मनस्तवेहितम्। श्लोका 7 यतश्च नित्योऽहमतो न चान्यथा विकारयोगे हि भवेदनित्यता सदा प्रभातोऽहमतो हि चाद्वयो विकल्पितं चाप्यसदित्यवस्थितम्। श्लोका 8 अभावरूपं त्वमसीह हे मनो निरीक्ष्यमाणे न हि युक्तितोऽस्तिता सतो ह्यनाशदस्यतोऽपि अजन्मतो द्वयं च तेतस्तव नास्ति तेष्यते। श्लोका 9 द्रष्टा च दृश्यं च तथा च दर्शनं भ्रमः स सर्वस्तव कल्पितो हि सः दृशेश्च भिन्नं न हि दृश्यमीक्ष्यते स्वपन्न विभूते च तथा न भिद्यते। श्लोका 10 विकल्पना चापि तथा द्वया भवेद् अवस्तु योगात् तदलात चक्रवत् न शक्तिभेदोऽस्ति यतो न चात्मनां ततो द्वयत्वं श्रुतितो वसीयते। श्लोका 11 मिथश्च भिन्ना यदि ते हि चेतनाः क्षयस्तु तेषां परिमाणयोगतः ध्रुवो भवेद्भेदवतां हि दृष्टतो जगत्क्षयश्चापि समस्तमोक्षतः। श्लोका 12 न मेऽस्ति कश्चिन् न च सोऽस्मि कस्यचित् यतो द्वयोऽहं न हि चास्ति कल्पितम् अकल्पितश्चास्मि पुरा प्रसिद्धितो विकल्पनायाद्वयमेव कल्पितम्। श्लोका 13 विकल्पना चाप्यभवे न विद्यते सदन्यदित्येव मतो न नास्तिता यतः प्रवृत्ता तव चापि कल्पना पुरा प्रसिद्धेर्न च तद्विकल्पितम्। श्लोका 14 असद्द्वयं तेऽपि हि यदीक्षते न दृष्टमित्येव न चैव नास्तिता यतः प्रवृत्ता सदसद्विकल्पना विचारवच्चापि तथा द्वयं च सत्। श्लोका 15 सदभ्युपेतं भवतोपकल्पितं विचारहेतोर्यदि तस्य नास्तिता विचारहानाच्च तहैव संस्थितं न चेत् तदिष्टं नितरां सदिष्यते। श्लोका 16 असत्समं चैव सदित्यपीति चेतनर्थवत्वात् खरशृङ्गतुल्यतः
अनर्थवत्वं त्वसति ह्यकारणं न चैव तस्मान् न विपर्ययेऽन्यथा। श्लोका 17। असिद्धतश्चापि विचारकारणाद् द्वयं च तस्मात् प्रसृतं हि मायया। श्रुतेः स्मृतेश्चापि तथा हि युक्तितः प्रसिद्धतीर्थं न तु युज्यतेऽन्यथा। श्लोका 18। विकल्पनाच्चापि विधर्मकं श्रुतेः पुरा प्रसिद्धेश्च विकल्पितं द्वयम् न चेति नेतीति तथा विकल्पितं निषिध्यतेऽत्र अप्यवशेषसिद्धये। श्लोका 19। अकल्पितप्येवमजाद्वयाक्षरे विकल्पयन्तः सदसच्च जन्मभिः स्वचित्तमायाप्रभवं च ते भवं जरां च मृत्युं च नियान्ति सन्ततम्। श्लोका 20। भवाभवत्वं तु न चेदवस्थितिः न तस्य चान्यस्त्विति जन्म नान्यथा। सतो ह्यसत्वादसतश्च सत्वतो न च क्रियाकारकम् इत्यतोऽप्यजम्। श्लोका 21। अकुर्वदिष्टं यदि वास्यकारकं न किञ्चिदन्यन् ननु नास्त्यकारकम्। सतो विशेषादसतश्च सच्युतौ तुलान्तयोर्यद्वद निश्चयान्न हि। श्लोका 22। न चेत् स इष्टः सदसद्विपर्ययः कथं भवः स्यात् सदसद्व्यवस्थितौ। विभक्तमेतद्द्वयमप्यवस्थितं न जन्म तस्माच्च मनो हि कस्यचित्। श्लोका 23। अताभ्युपेत्यापि भवं तवेक्षतो ब्रवीमि नार्थस्तव चेष्टितेन मे। न हानवृद्धि न यतः स्वतो सतो भवोऽन्यतो वा यदि वा स्थिता तयोः। श्लोका 24। ध्रुवा ह्यनित्याश्च न चान्ययोगिनो मिथश्च कार्यं न च तेषु युज्यते। अतो न कस्यापि हि किञ्चिदिष्यते स्वयं हि तत्त्वं न निरुक्तिगोचरम्। श्लोका 25। समं तु तस्मात् सततं विभातवद् द्वयाद् विमुक्तं सदसद्विकल्पितात्। निरीक्ष्य युक्त्या श्रुतितश्च बुद्धिमान् अशेषनिर्वाणमुपैति दीपवत्। श्लोका 26। अवेद्यमेकं यदनन्यवेदिनां कुतार्किकाणां च सुवेद्यमन्यथा। निरीक्ष्य चेत्थं त्वगुणग्रहो गुणं न याति मोहं ग्रहदोषमुक्तितः। श्लोका 27। अतोऽन्यथा न ग्रहनाश इष्यते विमोहबुद्धेः ग्रह एव कारणम्। ग्रहोऽप्यहेतुः अनलस्त्वनिन्धनो यथा प्रशान्तिं परमां तथा व्रजेत्। श्लोका 28। विमथ्य वेदोदधितः समुद्धृतं सुरैर्महाब्देस्तु यथा महात्मभिः तथामृतं ज्ञानमिदं हि यैः पुरा नमो गुरुभ्यः परमीक्षितं च यैः। आदिशंकरास् उपदेशसाहस्री Chapter 18 Shloka 121 to end of Shloka. As the Shloka is too long for a single video, I have divided the entire Shlokas into 4 parts. This is the 4th and the last part. Shloka 121. Samyak samshayamityoktaha
प्रत्यया व्यभिचारिणः एकैवावगतिस्तेषु भेदस्तु प्रत्ययार्पितः। श्लोक 122 आधिभेदाद् यथा भेदो मणेरवगतेस्तथा अशुद्धिः परिणामश्च सर्वं प्रत्ययसंश्रयात्। श्लोक 123 प्रथमं ग्रहणं सिद्धिः प्रत्ययानामिहान्यतः आपरोक्ष्यात् तदेवोक्तम् अनुमानं प्रदीपवत्। श्लोक 124 किमज्ञं ग्राह्येत् कश्चिद् प्रमाणेन तु केनचित् विनैव तु प्रमाणेन निवृत्त्यान्यस्य शेषतः। श्लोक 125 शब्देनैव प्रमाणेन निवृत्तिश्चेदिहोच्यते अध्यक्षस्य प्रसिद्धवात् शून्यतैव प्रसज्यते। श्लोक 126 चेतनस्त्वं कथं देह इति चेन्नाप्रसिद्धितः चेतनस्यान्यता सिद्धावेवं स्यादन्यः नतः। श्लोक 127 अध्यक्षः स्वयमस्त्येव चेतनस्यापरोक्षतः तुल्य एवं प्रबोधः स्याद् अज्ञस्य सत्त्ववादिनाम्। श्लोक 128 अहमज्ञासिषं चेदम् इति लोकस्मृतेरिह करणं कर्म कर्ता च सिद्धास्त्वेकक्षणे किल। श्लोक 129 प्रामाण्येऽपि स्मृतेः शीघ्र्याद् यौगपद्यं विभाव्यते क्रमेण ग्रहणं पूर्वं स्मृतेः पश्चात् तथैव च। श्लोक 130 अज्ञासिषम् इदं मां चेति अपेक्षा जायते ध्रुवम् विशेषोपेक्षते यत्र तत्र नैवैककालता। श्लोक 131 आत्मनो ग्रहणे चापि त्रयाणामिह संभवात् आत्मन्यासक्तकर्तृत्वं न स्यात् करणकर्मणः। श्लोक 132 व्याप्तुमिष्टं च यत्कर्तुः क्रियया कर्म तत् स्मृतम् अतो हि कर्तृतन्त्रत्वं तस्येष्टं नान्यतन्त्रता। श्लोक 133 शब्दाद् वानुमितेर्वापि प्रमाणाद्वा तथोऽन्यतः सिद्धिः सर्वपदार्थानां स्यादज्ञं प्रति नान्यथा। श्लोक 134 अध्यक्षस्यापि सिद्धिः स्यात् प्रमाणेन विनैव वा विना स्वस्य प्रसिद्धिस्तु नाज्ञं प्रत्युपयुज्यते। श्लोक 135 तस्यैवाज्ञत्वमिष्टं चेद् ज्ञातत्वेऽन्यामितिर्भवेत् अन्यस्यैवाज्ञतायां च तद्विज्ञाने ध्रुवा भवेत्। श्लोक 136 ज्ञातता स्वामलाभो वा सिद्धिः स्यादन्यदेव वा ज्ञातत्वेनन्तरक्तौ त्वं पक्षौ संस्मर्तुमर्हसि। श्लोक 137 सिद्धिः स्यात् स्वात्मलाभश्चेद् यत्नस्तत्र निरर्थकः सर्वलोकप्रसिद्धत्वात् स्वहेतुभ्यस्तु वस्तुनः। श्लोक 138 ज्ञानज्ञेयादिवादेतः सिद्धिर्ज्ञातत्वमुच्यते अध्यक्षाध्यक्षयोः सिद्धिं ज्ञेयत्वं नात्मलाभता। श्लोक 139 स्पष्टत्वं कर्मकर्तादेः सिद्धता यदि कल्प्यते स्पष्टता स्पष्टते स्यातां
अन्यस्यैव न चात्मनः। श्लोका 140। अद्रष्टुर्नैव चान्धस्य स्पष्टीभावो घटस्य तु कर्त्रा देहे स्पष्टतेष्टा चेद् द्रष्टृताध्यक्षकर्तृका। श्लोका 141। अनुभूतेः किमन्यस्मिन् स्यात् तवापेक्षया वद। अनुभवितरीष्टा स्यात् सोऽप्यनुभूतिरेव नः। श्लोका 142। वाक् अभिन्नोऽपि हि बुद्ध्यात्मा विपर्यासितदर्शनैः ग्राह्यग्राहकसंवित्ति भेदवानिव लक्ष्यते सिक्। श्लोका 143। भूतिर्येषां क्रिया सैव कारकं सैव चोच्यते सत्वं नाशित्वमस्याश्चेत् सकर्तृत्वं तथेष्यताम् न कश्चित् चेष्यते धर्म इति चेत् पक्षः नताम्। श्लोका 144। नन्वस्तित्वादयो धर्मा नास्तित्वादिनिवृत्तयः न भूतेस्तर्हि नाशित्वं स्वालक्षण्यं हि ते। श्लोका 145। स्वलक्षणावधिर्नाशो नाशो नाशनिवृत्तिता अघोरसत्वं गोत्वं ते न तु तद्गोः स्वलक्षणम्। श्लोका 146। क्षणवाच्योऽपि योऽर्थः स्यात् सोऽप्यन्याभाव एव ते भेदाभावेऽप्यभावस्य भेदो नामभिरिष्यते। श्लोका 147। नामभेदैरनेकत्वम् एकस्य स्यात् कथं तव अपोहो यदि भिन्नानां वृत्तिस्तस्य कथं गवी। श्लोका 148। नाभावा भेदकाः सर्वे विशेषा वा कदाचन नाम जात्यादयो यद्वत् संविदस्ते विशेषतः। श्लोका 149। प्रत्यक्षम् अनुमानं वा व्यवहारे यदिच्छसि द्रियादारकभेदैः तदभ्युपेयं ध्रुवं भवेत्। श्लोका 150। तस्मान् नीलं तथा पीतं घटादिर्वा विशेषणं संविदस्तदुपेत्यं स्याद् येन चाप्यनुभूयते। श्लोका 151। रूपादीनां यथान्यस्याद् ग्राह्यत्वाद् ग्राहकस्तथा प्रत्ययस्य तथान्यस्याद् व्यञ्जकत्वात् च दीपवत्। श्लोका 152। अध्यक्षस्य दृशेः कीदृक् सम्बन्धः सम्भविष्यति अध्यक्रियेण तु दृश्येन मुक्त्वान्यो द्रष्टृदृश्यताम्। श्लोका 153। अध्यक्षेण कृत्वा दृष्टिर्दृश्यं व्याप्नोत्यतापि वा नित्याध्यक्षकृतः दक्षिद् उपकारो भवेत् धियाम्। श्लोका 154। न चोक्तस्थन्निभत्वं प्राक् संव्याप्तिश्च घटादिषु यथा लोकादिसंव्याप्तिः व्यञ्जकत्वाद्ध्यस्तथा। श्लोका 155। आलोकस्थो घटो यद्वद् बुद्ध्यारूढो भवेत् तथा धीव्याप्तिः स्याद् घटारोः धियो व्याप्तौ कर्मो भवेत्। श्लोका 156। पूर्वं स्यात् प्रत्ययव्याप्तिः ततोऽनुग्रह आत्मनः कृत्स्नाध्यक्षस्य सोयुक्तः कालाकाशादिवत् क्रमः। श्लोका 157। विषयग्रहणं यस्य कारणापेक्षया भवेत् सत्येव ग्राह्यशेषे च परिणामी स चित्तवत्। श्लोका 158।
अध्यक्षो अहम् इति ज्ञानं बुद्धेरेव विनिश्चयः नाध्यक्षस्य विशेषत्वान् न तस्यास्ति परो यतः श्लोक 159 कर्त्रा चेदहमित्येवम् अनुभूयेत मुक्तता सुखदुःख विनिर्मोको नाहङ्कर्तरि युज्यते श्लोक 160 देहादावभिमानोत्थो दुःखीति प्रत्ययो ध्रुवम् कुण्डली प्रत्ययो यद्वत् प्रत्यगात्मभिमानिनाम् श्लोक 161 बाध्यते प्रत्ययेनेह विवेकेन विवेकवान् विपर्यये सदन्तं स्यात् प्रमाणस्य प्रमाणतः श्लोक 162 दाहच्छेदविनाशेषु दुःखित्वं नान्यथात्मनः नैव ह्यन्यसदाहाद् आवन्यो दुःखी भवेत् क्वचित् श्लोक 163 अस्पर्शत्वाद् अदेहत्वान् नाहं दाह्यो यतः सदा तस्मान् मिथ्याभिमानोत्थं मृते पुत्रे मृतिर्यथा श्लोक 164 कुण्डल्यहमिति ह्येतद् बाध्येतैव विवेकिनां दुःखीति प्रत्ययस्तद्वत् केवलाहं धिया सदा श्लोक 165 सिद्धे दुःखित्व इष्टं स्याद् तच्चकित्वं सदात्मनः मिथ्याभिमानतो दुःखी तेनार्थापादनक्षयः श्लोक 166 अस्पर्शोऽपि यथा स्पर्शम् अचलश्चलनादि च अविवेकात् तथा दुःखं मानसं चात्मनीक्षते श्लोक 167 विवेकात्मधिया दुःखं नुध्यते चल्चादिवत् अविवेकस्वभावेन नमो गच्छत्यनिच्चतः श्लोक 168 तदानुदृश्यते दुःखं नैश्चल्ये नैव तस्य तत् प्रत्यगात्मनि तस्मात् तद्दुःखं नैवोपपद्यते श्लोक 169 त्वं सतोर्तुल्यनीलतान् नीलाश्ववदिदं भवेत् निर्दुःखवाचिना योगात् त्वं शब्दस्य तदर्थथा श्लोक 170 प्रत्यगात्माभिहानेन तच्छब्दस्य युतेस्तथा दशमस्त्वम् असीत्येवं वाक्यं स्यात् प्रत्यफात्मनि श्लोक 171 स्वार्थस्य ह्यप्रहाणेन विशिष्टार्थ समर्पकौ प्रत्यगात्मावगत्यन्तौ नान्योर्थोऽर्थात् विरोध्यतः श्लोक 172 नवबुद्ध्यपहाराद्धि स्वात्मानं दशपूरणम् असस्यं ज्ञातुमेवेच्छेत् स्वमात्मानं जनस्तथा श्लोक 173 अविद्याबद्धचक्षुष्ट्वात् कामापहृतधीः सदा विविक्तं दृशिमात्मानं नेक्षते दशमं यथा श्लोक 174 दशमस्त्वमसीत्येवं तत्त्वमस्यादिवाक्यतः स्वमात्मानं विजानाति कृत्स्नान्तः करणे क्षणम् श्लोक 175 इदं पूर्वमिदं पश्चात् पदं वाद्ये भवेदिति नियमो नैव वेदेऽस्ति पदसङ्गत्यमर्थतः श्लोक 176 वाक्ये हि श्रूयमाणानां पदानामर्थसंस्मृतिः अन्वयव्यतिरेकाभ्यां ततो वाक्यार्थबोधनम् श्लोक 177 यदा नित्येषु वाक्येषु पदार्थस्तु विविच्यते वाक्यार्थज्ञानसङ्क्रान्त्यै तदा प्रश्नो न युज्यते
श्लोका 178 अन्वय व्यतिरेकोक्तिः पदार्थस्मरणाय तु स्मृत्य भावे न वाक्यार्थो ज्ञातुं शक्यो हि केनचित्। श्लोका 179 तत्त्वमस्यादिवाक्येषु त्वं पदार्था विवेकतः व्यज्यते नैव वाक्यार्थो नित्यमुक्तोऽहमित्यतः। श्लोका 180 अन्वय व्यतिरेकोक्तिः तद्विवेकाय नान्यथा त्वं पदार्थ विवेके हि पाणावर्पितविल्ववत्। श्लोका 181 वाक्यार्थो व्यज्यते चैवं केवलोऽहं पदार्थतः दुःखीत्येतदपोहेन प्रत्यगात्मविनिश्चयात्। श्लोका 182 तत्रैवं सम्भवत्यर्थे श्रुतः नाश्रुतार्थदिः नैवं कल्पयितुं युक्ता पदवाक्यार्थकोविदैः। श्लोका 183 प्रत्यक्षादीनि भादेरन् कृष्णलादिषु पाकवत् अक्षयादिनिभैरेतैः कथं स्याद् वाक्यबाधनम्। श्लोका 184 दुःख्यस्मीति सति ज्ञाने निर्दुःखीति न जायते प्रत्यक्षादिनिभत्वेऽपि वाक्यान् न व्यभिचारतः। श्लोका 185 स्वप्ने दुःख्यहमध्यासं दाहच्छेदादिहेतुतः तत्कालभाविभिः वाक्यैः न बाधः क्रियते यदि। श्लोका 186 समाप्तेस्तर्हि दुःखस्य प्राक्च तद्बाधयिष्यताम् न हि दुःखस्य सन्तानो भ्रान्तेर्वा दृश्यते क्वचित्। श्लोका 187 प्रत्यगात्मन आत्मत्वं दुःख्यस्मीत्यस्य बाधया दशमं नवमस्येव वेदचेदविरुद्धता। श्लोका 188 नित्यमुक्तत्वविज्ञानं वाक्याद्भवति नान्यतः वाक्यार्थस्यापि विज्ञानं पदार्थस्मृतिपूर्वकम्। श्लोका 189 अन्वयव्यतिरेकाभ्यां पदार्थ